अजन्य निराकार तु साकार मङ्गलम् ॐ मङ्गलम् ओंकार मङ्गलम् सोममङ्गलम् सारधार मङ्गलम् तार मङ्गलम् देव महादेव तु दातार मङ्गलम् अजन्य निराकार तु साकार मङ्गलम् ॐ मङ्गलम् ओंकार मङ्गलम् सोममङ्गलम् सारधार मङ्गलम् तार मङ्गलम् देव महादेव तु दातार मङ्गलम् अजन्य निराकार तु साकार मङ्गलम् ॐ मङ्गलम् ओंकार मङ्गलम् सोममङ्गलम् सारधार मङ्गलम् देव महादेव तु दातार मङ्गलम् अजन्य निराकार तु साकार मङ्गलम् ॐ मङ्गलम् ओंकार मङ्गलम् सोममङ्गलम् सारधार मङ्गलम् देव महादेव तु दातार मङ्गलम् अजन्य निराकार तु साकार मङ्गलम् ॐ मङ्गलम् ओंकार मङ्गलम् सोममङ्गलम् सारधार मङ्गलम् तार मङ्गलम् ॐ इष्टलिङ्गाय ते नमः। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्वमानोद्भवाय नमः। ॐ वामदेवाय नमो ॐ ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतधमनाय नमो मनोन्मनाय नमः। ॐ अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वैः स्नापयामि। ॐ आनन्दरक्षणं तापत्रयाविधे। ॐ इष्टलिङ्गाय ते नमः। क्षीरेण स्नापयामि मूलेन मन्त्रेण शुद्धिपरायणे दुःखापसंहानम् एकबिल्वं शिवार्पणम्। ॐ त्रिशाकं स्वर्णपात्रे निवेशितं निराजितं मया भक्तिगृहाण परमेश्वर। नमः शिवाय शान्ताय नमः सोमाय शम्भवे नमः शिवाय कल्याणपतये नमो नमः स्वाहा। ॐ चातुर्माशात्मनि शिखायै षट्। ॐ निरूढवशुबन्धात्मनि कवचाय हुम्। ॐ ज्योतिष्ठोमात्मनि नेत्रत्रयाय वौ षट्। ॐ सर्वतत्त्वात्मनि अस्त्राय पट्। ॐ भूर्भुवस्सुवरोक्षे दिग्बन्धः ध्यानम्। आपातालनभस्तरान्तभुवना ब्रह्माण्डमाविष्पुर ज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुभान्ताम्। ॐ शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय। चक्षुश्च मे श्रोत्रं च मे अङ्गानि च शिङ्गिणे स्तेनानां पतये नमो नमः। सोपद्यो जागृत्सेभ्यो नमो गणेभ्यो गणपतिभ्यश्च नमो श्रीपूर्णतरं च मे अक्षितिश्च नमाय च गुरुध्वने च नमो अग्र्याय च प्रथमाय च नमो आशवे च दाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमः गण्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिश्रियाय मरुतश्च इन्द्रश्च विश्वेशदेवाय भाव्यश्च मणिपतिश्च उपागुंसुश्च मे अन्तर्यामधीयसे च नमो वृक्षेभ्यो हरिकेशभ्यो नमस्ताराय च स्तारकाय च ताय ते नमो आत्मलिङ्गाय ते नमः।
हरः ॐ न अर्कश्च न सूरश्च न प्राणश्च न अश्व ॐ नमाय तपसे कपद्मे क्षयद्वीराय प्रभदालोके तनयमान भगवः यास्ते सं प्राणो यज्ञेन कल्पतां पाम्यां नमो अस्तु अयं मे विजश्च क्रतुश्च सुवश्च मूर्धावधाने शर्ंषद्विश्वदेवासु देवेदगं सर्वं जातमग्रतः तेन देवाय ध्या आशनन्तरिक्षं शीर्ष्णुदौ समवर्तत पद्भ्यामुषसूत्रात् तथा लोकागमकल्पयन् वेदाहमेतनो अहोरात्रिपार्श्वनक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण ॐ तश्चन्योरारुणे महे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेसजं शत्रुमस्तु विपदे शत्रुपुष्पदे ॐ स्वाद्वित्वा स्वादनां तीव्रां त्रिवेण अमृतामृतेन मधुमतिं मधुमता श्रीसां सदाशिवाय ते नमः ॐ सप्त प्राण प्रभुवन्ति तस्मात् सप्ता सप्त जिह्वाः सप्तैमे लोकायेषु चरन्ति प्राणा गुहाशयां निहित सप्त सप्तात् समुद्रगिरयश्च सर्वे अस्मात् सन्दन्ते शन्तवः सर्वरूपाः आतश्च विश्ववोसुति रसाच्च येनैष भूतस्तिष्ठत्यन्तरात्माः ओम भीर्यवीर्यदतो नमाप्याय हरिवोवर्धमानः यदा स्तोत्रव्यमहि गोत्रा रुजासि भूयिश्च वाजानुतिशाम ब्रह्मा प्रवादिष्मो तन्नो महाशित्तम् अतः श्रीगुरु दक्षिणामूर्तये नमः अतः श्रीरुद्रकवच प्रारम्भः ओम अश्व श्रीरुद्रकवच स्तोत्र महामन्त्रस्य दुर्वास ऋषेः अनुष्टुप्यमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षके अहोरात्रमयं देवं रक्षातं निर्मितं पुरा रुद्रो मे जाग्रतः पातु पातु पार्श्वहनस्तथा शिरो मे ईश्वर पातु ललाटं नीललोहित नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयो पातु मे शम्भुर्नासिकायां स्था शिवः वागीश पातु मे जिह्वा मोष्ठौ पात्वाम्बिकापतिः श्रीकण्ठ पातु मे ग्रीवं बाहौ च एवं पिनाकदत्त हृदयं मे महादेव ईश्वरो व्यात्स्तनान्तरं नाभिं कुक्षिं च वक्षश्च पातु शिरो उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवः सर्वान् रक्षतु नः सर्वगात्राणि चिदाक्रमं वज्रशक्तिधरश्चैव पाशाङ्कुशधरस्तथा गण्डं शूलधरो नित्यं रक्षतु त्रिदशेश्वरः प्रासादेषु पदे चैव वृक्षमूलनदीतटे सन्ध्यायां राजभुवनविरूपाक्षास्तु पातु मां शीतोष्णतपकालेषु तुहिनद्रुमकण्ठके इत्यतरुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुर्वासमुनिकल्पितम् उमाख्यातं समानेन भयन्ते रविते मोक्षमाप्नुयात् त्राहि त्राहि महादेव त्राहि त्राहि महिमम त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरान्तक पाशकट्वाङ्ग दिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवेश त्राहि मां जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि मां भक्तवत्सल त्वञ्चित्वमादिमश्चैवं त्वं बुद्धिस्त्वम्बरायणः कर्मणा मनसा चैव त्वं बुद्धिश्चिदा सदा ज्वरवयं छिन्दे स्वग्रहवयं छिन्दे सर्वशत्रुनिवार्थ्यापि सर्वव्याधिनिवारणं रुद्रलोकं सगच्छति रुद्रलोकं सगच्छतु रमयति श्रीरुद्रकवचं सम्पूर्णम् अथ श्रीसूक्त प्रारम्भः ॐ हिरण्यवर्णां हरिणीं सुवर्णां रजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनवगामिने विश्वां हिरण्यं विन्दे गामश्वपुरुषाणहम् अश्वपूर्वामृतमध्यां हस्तिनाथ प्रबोधिनीं श्रियं देवी विपप्पये श्रीर्मा देवीर्दुषतां कांसोष्मितां हिरण्यप्राकारमाद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सिदान्तिरन्तरिक्षं शान्तिः शान्ति विश्वे देवा शान्ति ब्रह्म शान्ति सर्वं शान्तिः रेव शान्ति सामा शान्तिरेधिः अथ श्रीपाणिमन्त्रं पवित्रम् ॐ निधनपतये नमः ॐ निधनपदान्तिकाय नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः ॐ हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ शर्वाय नमः ॐ शर्वलिङ्गाय नमः
ओम शिवाय नमः ओम शिवलिंगाय नमः ओम आत्माय नमः ओम आत्मलिंगाय नमः ओम परमाय नमः ओम परमलिंगाय नमः ओम एतत् सोमस्य सूर्यस्य सर्वलिंगं स्थापयति पाणिमन्त्रं पवित्रम् ओम असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांतिः रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं शुद्धसुगन्धसुलेपिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं दक्षसुयज्ञविनाशविभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणावलिसेवितलिङ्गं भावै भक्तिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसभार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिंगाश्चर्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारं नीलबिल्वं शिवार्पणम् त्रिशाकैर्बिल्वपत्रैश्च अस्थित्रैकोमलैः शुभैः शिवपूजां करिष्यामि काशीक्षेत्रविभासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् सौराष्ट्रे सोमनाथ श्रीशैलमल्लिकार्जुनं उज्जयिन्यां महाकालम् ओंकारं ममलेश्वरम् परल्यां वैद्यनाथं च दाक्षिण्यां भीमाशङ्करं शेतुवन्दे रामेशं नागेशं दारुकावने वाराणस्यां विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारं कृष्णेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातपठेन्नरः सप्तजन्माकृतं पापं स्मरणेन विनश्यति स्मरणेन विनश्यति स्मरणेन विनश्यति नमः।